కొంచెం పాస్ చేయండి, పాస్ చేయి.
भूताकारो भूतभव्यभवत्प्रभु भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वर नारसिंहवपु श्रीमान् केशव पुरुषोत्तमा सर्वशर्व शिवस्थानो भूतादिर्यव्यय संभवो भावनो भर्ता प्रभव प्रभुरीश्वर स्वयं शम्भुरादित्य विश्वराक्षो महास्वना अनादिनिधनो दाता विधाता दातुत्तमा अप्रमेयो ऋषिकेश पद्मनाभो मलप्रभु विश्वकर्मा मनुस्सृष्टा सविष्टास्तविनो ध्रुवः आनन्द शाश्वतं कृष्णो लोहिताक्ष प्रदर्शन प्रभूता श्रीगुप्तधामा पवित्रं मङ्गलं परम् ईशाना प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदना ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमा अनुत्तमो दुरादर्श कृतज्ञा कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभव अह संवत्सरो व्याला प्रत्यया सर्वदर्शना अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषा कपिलमेयात्मा सर्वयोगा विनिश्रुतः वसुर्वसुमना सद्य समात्मा सविनतसमा अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बहु विषयोनिषु चिस्रवा अमृता शाश्वतस्थानो वरारोहो महान्तपा सर्वदा सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कवी लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दंशा चतुर्भुजा ब्राह्विष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनप्रांशो अमोघो शुचिरूर्जितः अतीन्द्र संग्रहः सर्गो निरात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधु अतीन्द्रयो महामायो महासावो महाबल महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपु श्रीमान् अमेयात्मा महाधृजुर्तु महेश्वासो मयि भर्ता श्रीनिवासा सतां गतिम् अनिरुद्धसुरोत्तमा हिरण्यनाभ सुतपा पद्मनाभ प्रजापति अमृत्यु सर्वदुःसिंहा संघाता सन्धिमा स्थिरा अजो दुर्मर्शनश्चा विश्रुतात्मा सुरारिः गुरुरुत्तमो सत्य सत्यतमा प्रतापना बुद्ध स्पष्टाक्षरो मंत्र चंद्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वर औषधं जगतस्सेतु सत्यधर्म पराक्रमः भूतभव्यभवन्नाथा पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रभुः युगादिकृत्यगावत्तो नैकमायो महाशनम् अशुतप्रेतप्राणा महाभोगो महाधना नक्षत्रणे नक्षत्रे श्याम श्याम समीहना यज्ञो इज्जो महेज्जा क्रतुस्तत्रं सतांगति सर्वदर्शे निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदस्सुमपत्सूक्ष्मा सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विचारणः स्वापना स्वाशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्से रत्नगर्भो धनेश्वरा धर्मकृद्धर्मकृद्धा सत्यधर्मा त्रिविक्रमा महर्षि कपिलाचार्य तज्ञो मेदिनीपति त्रिपदाक्षिप्रत्यक्षा महावराहो गोविन्दा सुचेतनकनकाङ्गदि गुह्यो गदिरो कर्णो गुरुचक्रागदाधरा
वेदस्वाङ्गोषितं विष्णु सङ्घर्षणोच्युत वरुणो वारुणो वृक्षाक्षो महामनः भगवान् भगवानन्दी वनमाली हलायन आदित्यो हितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिया अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेम पृथ्वीः श्रीवत्सवक्षसीमासा श्रीमताम्बरा श्रीधर श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रया उदीर्णा सर्वतच्चक्षु अनीशा शाश्वतस्थिरा भूषयो भूषणो भूति विशोकाशोका शत्रुजे चतुर्तापनः नक्रोशो तुम्बरो शब्दशूदना साक्षी सप्तजिह्वा सप्तैधा सप्तवाहना अमूर्तिरजनभोषितो भयकृद्भयनाशनः अनुपवृषस्तु गुणो महान् अधृतसधृतशास्त्रा प्राग्वंशो वंशवर्धना बालकृत्यदितो योगी योगीश सर्वकामदः आश्रमाश्रमनक्ष्यामा सुकर्म वासुदेवाश्रयो मध्यो वासुदेवापरायणः सर्वपापा विशुद्धात्मा याति ब्रह्म सनातनम् वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि वयं नैवोपजायते इमं स्तवमदीयाना श्रद्धा भक्ति समन्वितः युज्येतात्मा सुभक्षान्ति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे नक्षत्रं कं दिशो पूर्वबोधदिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्तते कृष्णस्य चराचरम् इंद्रियाणि मनोबुद्धि सत्त्वं तेजो बलं कृते वासुदेवात्मकान्यागो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं परिकल्पितः आचार प्रभवो धर्मो धर्मस्य प्रभुरक्षितः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगत् पद्मपत्र विशालाक्षा पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां गाता वामजनार्दन श्रीभगवानुवाच व्योमायाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकसेवस्यासितं ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेवा नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ पार्वत्युवाच येनोपायेन लघुना विष्णो नाम सहस्रकम् पठ्यते पण्डितै नित्यं श्रोतुमिच्छामि प्रभो ईश्वरोवाच श्रीराम राम रामेति हरे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः संजयोवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवानी तिर्मतिर्मम श्रीभगवानुवाच अनन्यां चिन्तयन्तो मां ये जनावलम्बम् लक्ष्मी नृसिंहचरणाब्जमधुप्रदेन स्तोत्रं कृतं शुभकरं भुवि शङ्करे लोकसकले कृतनित्यकर्म सम्प्राप्य दुःखसकलेन्द्रियमृत्युनाश सङ्कल्पसिन्धुतनया कुचकुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्
शून्यमजहं व्ययमप्रमेयम् आदित्यरुद्र लक्ष्मी नृसिंह मम देहि करावलम्बम् माता नृसिंहश्च पिता नृसिंह भ्राता नृसिंहश्च सखा नृसिंह विद्या नृसिंहो द्रविणं नृसिंह लक्ष्मी नृसिंह मम देहि करावलम्बम् तरङ्गधवलाङ्ग रमास्थिताङ्ग शृङ्गार सुन्दर
स्तंभपूजार्थम इदम उग्रम वीरम महाविष्णुवारांतम नरसिंहम भीषणं भद्रं दोहं जातुसे लक्ष्मीनारसिंह स्वामिने नमः उग्रं वीरं महाविष्णुवारांतम नरसिंह स्वामी देवताः इदं स्तंभपूजार्थम इदं हिरण्यकस्पादातम इदं ओम उग्रं वीरं महाविष्णुवारांतम नरसिंहं भीषणं भद्रं दोहं जातुः लक्ष्मीनारसिंह स्वामिने नमः ओम श्रीमते महाबहुयं पुण्यामि ओम अप्रमेया पराक्रमाय महाजंघै पूजयामि ओम भक्ताः नभप्रदायिने महागतिं पूजयामि ओम कुष्ठाय महाधुरं पूजयामि ओम सकलग्रीवाय महाकण्ठं पूजयामि ओम ज्वालाः मकाय महावक्त्रं पूजयामि ओम तीक्ष्णहस्ताय महाबन्धां पूजयामि ओम ब्रह्मण्ये महानासिकं पूजयामि ओम भक्तवत्सलाय महाश्रोत्रां पूजयामि ओम सोमसूर्याग्निलोचनाय महानेत्रं पूजयामि ओम उग्राय महाललाटं पूजयामि ओम ऋषिकेशाय महाशिरं पूजयामि ओम लक्ष्मीनारसिंहाय महाश्रवाङ्ग पूजयामि ओम नारसिंहाय नमः ओम महासिंहाय नमः दिव्यसिंहाय नमः ओम महाबलाय नमः ओम उग्रसिंहाय नमः ओम महादेव
महादेवाय नमः ओम स्तंभजाय नमः अनुग्रहालोचनाय नमः ओम रौद्राय नमः सर्वोद्भुताय नमः श्रीमते नमः ओम योगानन्दाय नमः त्रिविक्रमाय नमः हराय नमः ओम कोलाहाय नमः चक्रिणे नमः विजयाय नमः ओम जयवर्धन्ये नमः ओम पंचाननाय नमः ओम परस्तब्रह्मण्ये नमः अघोराय नमः घोरविक्रमाय नमः ओम ज्वालामुखाय नमः ज्वालामलने नमः महाज्वालाय नमः महाप्रभवे नमः ओम लीलाक्षाय नमः सहस्राक्षाय नमः ओम दुर्निरीक्षाय नमः प्रतापानाय नमः ओम महादाष्टाय धाय नमः प्रज्ञाय नमः ओम चण्डकोपिने नमः सदाशिवाय नमः ओम हिरण्याः कष्टध्वन्द्रे नमः दैत्यदारवन्दनाय नमः ओम गुणभद्राय नमः ओम महाभद्राय नमः महाबलभद्राय नमः ओम सुभद्राय नमः कलल्याय नमः विकाराय नमः ओम विकार्ते नमः सर्वाहर्ते नमः शिंशुभाराय नमः ओम त्रिलोकात्मने नमः ईशानाय नमः सर्वेश्वराय नमः ओम विभवे नमः भैरवडम्बराय नमः ओम दिव्याय नमः अच्युताय नमः कविमाधाय नमः ओम अदोक्षराय नमः अक्षराय नमः सर्वाय नमः ओम वनमालिने नमः पुरप्रदाय नमः विश्वम्बराय नमः ओम अद्भुताय नमः भव्याय नमः श्री विष्णवे नमः ओम पुरुषोत्तमाय नमः अनगास्त्राय नमः नखस्त्राय नमः ओम सूर्यज्योतिषे नमः सुरेश्वराय नमः सहस्रबाहवे नमः ओम सर्वज्ञानाय नमः सर्वसिद्धिप्रदायकाय नमः वज्राष्टाय नमः वज्रनकाय नमः महानन्दाय नमः परन्तावाय नमः ओम सर्वमन्त्रकारूपे नमः सर्वयन्त्राविधारणाय नमः ओम सर्वतन्त्रात्मदाय नमः अव्याय नमः स्वेक्ताय नमः भक्तवत्सलाय नमः वैशाख शुक्लोपदेवताय नमः शरणाङ्गतवत्सलाय नमः उदारकीर्ताय नमः ओम पुण्यात्मने नमः महात्मने नमः चण्डविक्रमाय नमः ओम वेदातकुब्जाय नमः भगवते नमः परमेश्वराय नमः ओम श्रीवत्सकाय नमः श्रीनिवासाय नमः जगत्पावधे नमः ओम जगन्माये नमः जगत्पराय नमः ओम जगन्नाथाय नमः महाकाय नमः ओम दीपप्रदे नमः परमात्मने नमः परस्तज्योतिषे नमः ओम निर्गुणाय नमः प्रवेशनां सदा अवरतत्वाय नमः परस्ताहदावने नमः ओम सचिदानन्दविग्रहाय नमः श्रीलक्ष्मी नरसिंहाय नमः परसर्वात्मने नमः धीराय नमः प्रह्लादपदकाय श्रीलक्ष्मी नारसिंहस्वामिदेवताः अष्टोत्तरशिलाभ्यामि नानाविध परमलपत्रपुष्पान् समर्पयामि इदं श्रीः साक्षात् श्रीरूपायाः श्रीः सत्यात्मतीर्थाः पादुकाः पूजयामि ओम श्री गुरुभ्यो देवताभ्यो नमः ओम सहस्रशीर्षाय नमः ओम सहस्रपादाय नमः ओम कृष्णाय नमः ओम गोविन्दाय नमः ओम गरुडध्वजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम अनन्ताय नमः ओम गोविन्दाय नमः अच्युतानन्त गोविन्दाय नमः साक्षात् सत्यात्मतीर्थ पादुकाः पूजयामि नानाविध कर्मणपत्रपुष्पान् समर्पयामि साङ्घं सायुधं स्वाहानं ससिद्धि पत्नीपुत्रपरिवारसमेतास्मिन् जग्रान्पिल्लिग्रामेण श्रीलक्ष्मीनारसिंहस्वामी देवता क्षेत्रसन्निधौ इदं श्रीलक्ष्मीनारसिंहस्वामी देवताः स्याः जन्माहादेताः इदं जन्म अन्तरेषु सकलाः लोककल्याणार्थं श्रीलक्ष्मीनारसिंहस्वामी देवताः सहिताः सत्यात्माः तीर्थपादाः पूजयामि नानाविध परमलपत्रपुष्पान् समर्पयामि साङ्घं सायुधं समामतनैवेद्यं समर्पयामि फलनैवेद्यं समर्पयामि आम्रफलनैवेद्यं समर्पयामि इदं ब्रह्मापलोकसितनौर्यनादिकेरसित नैवेद्यं समर्पयामि दशाङ्गुलं गुग्गुलोपेतं स्मरोहरं धूपमाघ्रापयामि दीपं दर्शयामि वनस्पतिं गुग्गुलोपेतं स्मरोहरं धूपदीपमहानैवेद्यानन्तरं मङ्गलनीराञ्जनं समर्पयामि
वेदेषु बुधेषु विज्ञत्वं वशतां निरतं रुद्रतं विष्णुतं ब्रह्मत्वं प्रजापतिः वज्रणगादिष्टां तन्नो नरसिंहः प्रचोदयात् ॐ तत्पुरुषाग्ने विष्णुप्रसन्नो लक्ष्मी प्रचोदयात् ॐ तत्पुरुषाग्ने चण्डिको तन्नो त्रिके प्रचोदयात् तत्पुरुषाग्ने वायुपुत्रां तन्नो हनुमः प्रचोदयात् तत्पुरुषाग्ने महादेव तन्नो रुद्र प्रचोदयात् ॐ तत्पुरुषाग्ने चक्रतुण्डः तन्नो नन्दी प्रचोदयात् तत्पुरुषाग्ने तन्नो आदित्य प्रचोदयात् तत्पुरुषाग्ने वेदात्मनः तन्नो ब्रह्म प्रचोदयात् तत्पुरुषाग्ने वज्रगादिष्टां तन्नो नरसिंहः प्रचोदयात् ब्राह्मादिपतिं ब्राह्मणोपतिं ब्रह्मशिवे सदाशिवस्तु वेदोक्तमन्त्रपुष्पाञ्जलिं द्रव्यामि इहानि कानि च पापानि च पावनं कुठानि च तानि दानि च न सञ्चैव दक्षिणे पदे पापाहं पापात्मसम्भवं त्रायमां कृपाय शरणां गतोऽस्मि अन्यदा शरणं नास्त्येव शरणं मम तस्मात् कारुण्यभवेन रक्ष रक्षाजनार्दनः आत्मप्रदक्षिणरूपामि चित्रं स्मयामि चामरं पूजयामि नृत्यं दर्शयामि आन्धोलिकराजोपचार भक्तोपचार शक्तोपचार सर्वोपचार स्म आत्मप्रदक्षिणपूर्वस्कारं स्मयामि गम्भीरं महासुन्दरं नृसिंहवीरं लक्ष्मीनरसिंहस्वामिनः एताभ्यो नमः सहस्राक्षाभ्यो नमः सहस्रपादाय नमः नमः अच्युताय नमः अनन्ताय नमः तक्षकाय नमः श्रीलक्ष्मीनरसिंहाय नमः इदं चामरं बीजयामि नृत्यं दर्शयामि विश्वपालो समृद्धिं निर्माणो पुरुषपालो शरामि एताभ्यों सहस्राक्षाभ्यो नमः श्रीलक्ष्मीनरसिंहस्वामिने नमः इदं चामरं बीजयामि इदं रक्षां धारयामि इदं श्रीलक्ष्मीनरसिंहस्वामिने नमामि एताभ्यो नमः सहस्राक्षाभ्यो नमः अस्याः चामरं बीजयामि श्रीलक्ष्मीनरसिंहस्वामिने नमः चामरं बीजयामि इदं चित्रं धारयामि इदं श्रीलक्ष्मीनरसिंहस्वामिने नमः इदं श्रीलक्ष्मीनरसिंहस्वामिने नमः इदं चामरं धारयामि एताभ्यो नमः सहस्राक्षाभ्यो नमः सहस्रपादाय नमः इदं अनन्ताय नमः श्रीलक्ष्मीनरसिंहाय नमः इदं चामरं बीजयामि इदं धारयामि एताभ्यो नमः नानाविध कर्मपुष्पादिर्पयामि चिन्मन्त्रहीनं अर्पणमस्तु कृष्णार्पणमस्तु हरि गुरुचरणारविन्दार्पणमस्तु प्रेमेनार्पणे स्वाहं दासानोस्तु अनन्तादुर्गं त्वं ब्रह्मा धजावोस्तु श्रीलक्ष्मीनरसिंहस्वामिदेवताः अनुग्रहकर्तारं स्याम् अच्युतं केशवं ब्रह्मणा जो अच्युतानंद जो जो मुकुंद जो अच्युतानंद जो जो मुकुंद लाली परमानंद राम गोविंद जो जो చంచలమైన ఆత్మలందుండని అలవాటు చేసిని ఉయ్యాల పలుమారు ఉచ్ఛ్వాస పవనమందుండని భావంబు తెలిపెని ఉయ్యాల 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 ఉదయాస్త శైలంబులనల కుంభములైన ఉడుమండలము మోసెనుయ్యాల అదరము అడ్డదూలంబైన అఖిలంబు నిండెని ఉయ్యాల ఉయ్యాల ఉయ్యాల
ఉయ్యాల ఉయ్యాల మేలు గట్లై మీకు మేఘమండలమెల్ల నీల శైలము వంటి నీ మేని కాంతికి నిజమైన తొడవాయే ఉయ్యాల నైరి రుచి ఉయ్యాల కమలకును భూపతికి కదలు కదలకు మిమ్ము కౌగిలింపగజేసె ఉయ్యాల అమరాంగనలకు నీ హాస భావ విలాస మందంగ చూపెని ఉయ్యాల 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 కమలాసనాదునలకు కన్నుల పండుగై గంధింపనలుదాయే ఉయ్యాల కమనీయమూర్తి విని ఉయ్యాల పలుమారు ఉచ్ఛ్వాస పవనమందుందని భావము తెలిపిని ఉయ్యాల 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 అయోధ్య నగరిలో అవతరించే శ్రీహరి అయోధ్య నగరిలో అవతరించే శ్రీహరి దుష్ట శిక్షణకు స్వామి స్వామి నవ్వులొలికే బాలునికి లాలిజో నారాయణ మూర్తికి లాలిజో నవ్వులొలికే బాలునికి లాలిజో కట్నం చేతికి అలానే అలానే ఉయ్యాలలే కాదు అదే మరి ఇవ్వమంటున్నాను ఏంటిది కట్నం అదే ఓపెన్ చేసి పెట్టేసి చేతికి ఇచ్చేసి వాళ్ళకి పోతాం నువ్వు వేస్తావా